हरिः ओं विघ्नेश्वराय नमः। श्रीमद्देवी भागवत महात्म्यन्तर्गता अथ चतुर्थोऽध्यायः। सूत उवाच इति श्रुत्वा कथां दिव्यां विचित्रां कुम्भसम्भवः शुश्रूषुः पुनराहिदं विशाखं विनयान्वितः। अगस्त्य उवाच देवसेनापते देव विचित्रेयं श्रुता कथा पुनरन्यच्च महात्म्यं वद भागवतस्य मे। स्कन्दोवाच मित्रावरुणसम्भूत मुने शृणु कथामिमां यत्र एकदेशमहिमा प्रोक्तो भागवतस्य तु वर्ण्यते धर्मविस्तारो गायत्रीमधिकृत्य च गायत्र्या महिमा यत्र तद भागवतमिष्यते भगवत्या इदं यस्मात् तस्माद् भागवतं विदुः। ब्रह्म विष्णु शिवाराध्या परा भगवती सा। ऋतवागिति विख्यातो मुनिरासेन्महामतिः तस्या पुत्रो भवत्काले गण्डां ते पोष्णभान्ति मे। सा तस्या जातकर्मादि क्रियाश्चक्रे यथाविधि चूडोपनयनादिश्च संस्कारानपि सोऽकरोत्। यत्र आरभ्य जातोऽसौ पुत्रस्तस्या महात्मनः तत एवाथ सा मुनिः शोक रोगाकुलोऽभवत्। रोषलोभ परितात्मा तथा मातापितस्य च बहुरोगार्धिता नित्यं शुचाद्दुःखे प्रताभ्रसं। रतवाक् सा मुनिश्चिन्तमवापभ्रस्सु दुःखितः किमेतत् कारणं जातं पुत्रो मेत्यन्तधुरमतिः। कस्यचिन्मुनिपुत्रस्य बलात् पत्नीं सहार च मेने शिक्षां पितुर्नासौ न च मातर्विमूढधिः। ततो विस्मृणचित्तस्तु ऋतवाग्ब्रवीदिदम् अपुत्रता वरं नृणां न कदाचित् कुपुत्रता पितॄन् कुपुत्रः स्वर्यातान्नृये पातयत्यपि यावज्जीवेत् सदा पितृः केवलं दुःखदायकः। पितृर्दुःखाय धिग्जन्म कुपुत्रस्य च पापिनः सौहृदं नोपकाराय नापकाराय वैवृणां। धन्यास्ते मानवालोके सुपुत्रो सद्गृहे स्थितः परोपकारशीलश्च पितुर्मातुः सुखावहः। कुपुत्रेण कुलं नष्टं कुपुत्रेण हतं यशः कुपुत्रेणेह चामुत्र दुःखं निरययातनः। कुपुत्रेणान्वयो नष्टो जन्म नष्टं कुभार्यया कुभोजनेन दिवसः कुमित्रेण सुखं कुतः। स्कन्दोवाच एवं दुष्टस्य पुत्रस्य दुष्टैराचरणैर्मुनिः तप्याम्नानो निसंकाले गत्वा गर्गमप्रक्षत्। ऋतवागुवाच भगवन् स्वामहं पृष्टो मिक्ष्यामि वद ततः प्रभो। ज्योतिःशास्त्रस्याचार्य पुत्रदौः शील्यकारुणं गुरु शुश्रूषया वेद अधीता विधिवन्मया। ब्रह्मचारव्रतं त्यक्त्वा विवाह विधिवत्प्रतः भार्यया सह गार्हस्थ्य धर्मश्चानुष्ठितो निशम्। पञ्चयज्ञविधानं च मया कारे यथाविधि नरकाद बिभ्यदा विप्र न तु कामसुखेक्षया गर्भधानं च विधिवत
पुत्रप्राप्त्यै मया कृतम् पुत्रो यममम दोषेण मातुर्दोषेण वा मुने जातो दुःखावहः पित्रोर्दुःशीलो बन्धुशोकदः एतन्निःशम्यवचनम् गर्गाचार्यो मुनिस्तदा विचार्य सर्वं तद्धेतुम् ज्योतिर्विद्वाचमब्रवीत् गर्ग्योवाच मुने नैवापराधस्ति न मातुर्ण्या कुलस्य च रेवत्यन्तं तु गण्डान्तं पुत्रदौःशील्यकारणम् दुष्टे काले यतो जन्म पुत्रस्य तव भूमुने तेनैव तौ दुःखाय नान्यो हेतुर्मनागपि तद्दुःखशान्तये ब्रह्मन् जगतां मातरं शिवां समाराधय यत्नेन दुर्गां दुर्गतिनाशिनीं गर्गस्य वचनं श्रुत्वा ऋतवाकक्रोधमूर्च्छितः रेवतीं तु सशापासौ यो मनः पततु रेवती दत्ते शापेतु तेनाथ पुष्णं च पपातखात् कुमुदाद्रभासमानं सर्वलोकस्य पश्यतः ख्यातौ रैवत कस्याभूत्तपातात् कुमुदाचलः अतीवरमणीयस्य ततः प्रभृतिष्वप्यभूत् दत्त्वा शापं च रेवत्यै गर्गोक्तविधिना मुनिः समाराध्याम्बिकां देवीं सुखसौभाग्यभागभूत् स्कन्दोवाच रेवात्रक्षस्य यत तेजस्तस्माज्जाता तु कन्यका रूपेण प्रतिमा लोके द्वितीया श्रीरिवाभवत् अथ तामप्रमुच्य कन्यां रेवती कान्ति सम्भवा दृष्टवा नाम चकारास्य रेवती ते मुदा मुनिः निन्येथ स्वाश्रमे चैनां पोषयामास धर्मतः ब्रह्मर्षिः प्रमुचो नाम कुमुदाद्रौ श्रुतामिव अथ कालेन च प्रौढां दृष्ट्वा तामरूपशालिनीं स मुनिश्चिन्तयामास कोस्या योग्यो वरो भवेत् बहुधान्मे संस्तस्य नाससादोचितं पतिं ततोऽग्निशालां संविश्य मुनिस्तुष्टावपावकं कन्यावरं तदा प्रेत अस्तमपि हय्यभाट् धर्मेष्ठो बलवान् वीरः प्रियवागपराजितः दुर्दमो भविता भर्ता मुनिस्याः पृथिवीपतिः इति श्रुत्वा वचुवह्निः प्रसन्नो भूनमुनस्तदा दैवादाख्येट व्याजात तत्क्षणादागतो नृपः दुर्दमो नाम मेधावी तस्याश्रमपदं मुनिः पुत्रो विक्रमशीलस्य बलवान् वीर्यभक्तरः कालिन्दी जठरे जातः प्रियव्रतकुलोद्धवः मुनेराश्रममाभिस्य तमदृष्ट्वा महामुनिम् आमन्त्र्य तामप्रियेच्चेति रेवतीं पृष्टवान् नृपः राजोवाच महर्षिर्भगवानस्मादाश्रमात् क्व गतः प्रिये तत्पादौ द्रष्टुमक्ष्यामि वद कल्याणे तत्त्वतः कन्यौवाच अग्निशालामुपगतु महाराज महामुनिः निश्चक्रामाश्रमात् तूर्णम् राजाप्याकर्ण्य तद्वचः अथाग्निशाला द्वारस्थं राजानं दुर्दमं मुनिः राजलक्ष्मण संयुक्तं पश्यत प्रश्रयानतं प्रणनाम च तं राजा मुनिः शिष्यमुवाच गौतमानि यतामर्घ्य
मर्घ्या योग्योऽस्ति भूपतिः आगतिश्चिरकालेन जामात्येति विशेषतः इत्युक्त्वार्घ्यं ददौ तस्मै सोऽपि सग्राह चिन्तयन् मुनिरासनमाशीनं गृहीतार्घ्यं च भूपतिम् आशीर्भिरभिनन्द्याथ कुशलं चाप्यप्रक्षत अतीतेनामयं राजन् बलकोशेषु हृद्रूच भृत्ये माते पुरे देशे तथात्मनि जनाधिप भार्यास्ति ते कुशलिनी यतः सात्रैव तिष्ठति अतो न प्रेक्ष्याम्यस्यास्ति चान्याः सामकुशलं वद राजोवाच भगवंस्त्वत्प्रसादेन सर्वत्रानामयं मम एतत् कुतूहलं ब्रह्मन् मद्भार्या कात्र विद्यते ऋषिर उवाच रेवती नाम ते भार्या रूपेण प्रतिमा भुवि विद्यतेऽत्र कथं पत्नीं तां न वेत्ति महीपतिः राजोवाच सुभद्राद्यास्तु या भार्या मम सन्ति व्रहे विभो जानामि तास्तु भगवन् नैव जानामि रेवतीं ऋषिर उवाच प्रियेति साम्प्रतं राजम् अस्त्वयोक्ताया महामते या विस्मृता क्षणः देव या ते शलाघ्यतमा प्रिया राजोवाच त्वयोक्तं यन्मृषा तन्नो तथैवा मन्त्रता मया मुने दुष्टो न मे भावः कोपं मा कर्तुमर्हसि ऋषिर उवाच राजन्नक्तं त्वया सत्यं न भावो दूषितस्तव वह्निना प्रेरितेनेत्थं भवता व्याहृतं वचः अद्य पुष्टो मया वह्निः कोऽस्या भर्ता भविष्यति तेनोक्तं दुर्धमो राजा भविता स्याः पतिर्ध्रुवम् तदा दत्स्व मया दत्तामिमां कन्यां महीपते प्रियेत्या मन्त्रता पूर्वं महाविचारं कुरुष्व भुः श्रुत्वैततसो भवत तूष्णीं चिन्तयन् मुनिभाषितं वैवाहिकं विधिं तस्य मुनिः कर्तुं समुद्यतः अथोद्यतं विवाहाय दृष्टवा कन्या ब्रवीन्मुनिं रेवत्रक्षे विवाहो मे तात कर्तुं त्वमर्हसि ऋषिर उवाच वत्से विवाहयोग्यानि सन्त्यन्यर्क्षाणि भूर्विशः रेवत्यां कथमुद्वाहः पौष्णभं नदिवे स्थितं कन्या उवाच रेवत्रक्षं विना कालो ममोद्वाहुचितो नहि अतः सम्प्रार्थयाम्येत विवाहं पौष्णभे कुरु ऋषिर उवाच ऋतवाङ्गमुनिना पूर्वं रेवतीभं निपातितं भान्तरे छिन्नेते प्रीतिर्विवाहः स्यात् कथं तव कन्या उवाच तपः किं तप्तवानेक ऋतिवागेव केवलं भवता किं तपो निदृक् तप्तं वाक्कायमानसैः जगत्स्रष्टुं समर्थस्तं व्यज्ञाहं ते तपोबलं रेवत्रक्षं दिवि स्थाप्य ममोद्वाहं पितः कुरु ऋषिर उवाच एवं भवतु भद्रं ते तथैव तं ब्रवीषि मां तत्प्रति सोममार्गेऽहम् स्थापयाम्यः पूष्णभम् स्कन्दोवाच एवमुक्त्वा मुनिस्तूर्णं पौष्णभं स्वतपोबलात् यथा पूर्वं तथा चक्रे सोममार्गे घटोद्भव रेवती नाम्न नक्षत्रे विवाहविधिना मुनिः रेवती प्रददौ राज्ये
दुर्दमाय महात्मने कृत्वा विवाहं कन्याया मुनिराजानं ब्रवीत् किं ते भिलसितं वीर वद तत्पूरयाम्यहं राजुवाच मनः स्वायुं भवस्याहं वंशे जातोऽस्मि हे मुने मनवन्तराधिपं पुत्रं त्वत्प्रसादाच्च कामये मुनिरुवाच यद्ये सा कामना तेस्ते देव्या आराधनं कुरु भविष्यत्येव ते पुत्रो मनुर्मनवन्तराधिपः देवी भागवतं नाम पुराणं यत् पञ्चमम् पञ्चक्रत्वस्तु तच्छ्रुत्वा लप्यसे भिमतं श्रुतं रेवत्यां रैवतो नाम पञ्चमो भविता मनुः वेद वीक्षास्त्रतत्त्वज्ञौ धर्मवान् पराजितः इत्युक्तो मुनिना राजा प्रणम्य मुदितो मुनिं भार्यया सह मेधावी जगामनगरं निजं पित्रे पैतामहं राज्यं चकार स महामतिः पालयामास धर्मात्मा प्रजाः पुत्राणि वौरसान् एकदा लोमसो नाम महात्मा मुनिरागतः प्रणिपत्य तमभ्यर्च्य प्राञ्जलिश्चाब्रवीन्नृपः राजुवाच भगवन् त्वत्प्रसादेन श्रोतुमिच्छामि भो मुने देवी भागवतं नाम पुराणं पुत्रलिप्सया श्रुत्वा वाचं प्रजा भर्तुः प्रीतः प्रोवाच लोमसः धन्योऽसि राजंस्ते भक्तिर्जाता त्रैलोक्यमातरि सुरासुरनराराध्या या परा जगदम्बिका तस्यां चेद्भक्तिरुत्पन्ना कार्या सिद्धिर्भविष्यति अधस्त्वां श्रावयिष्यामि श्रीमद्भागवतं नृप यस्या श्रवणमात्रेण न किञ्चिदपि दुर्लभम् इत्युक्त्वा वासुदिने ब्रह्मन् कथारम्भ मथाकरोत् पञ्चक्रत्वः स शुश्राव विधि वब्धार्यया सह समाप्तदिवसे राजा पुराणं च मुनिं तथा पूजयामास धर्मात्मा मुदा परमया युतः भूत्वा नवार्णमन्त्रेण भोजयित्वा कुमारिकाः वाडवांस सपत्नीकान् दक्षिणाभिरतोषयत् अथ कालेन क्रियत भगवत्याः प्रसादतः गर्भं दधार साराज्ञी लोककल्याणकारकं पुण्येथ समये प्राप्य व्रहीः सुस्थानसङ्गतैः सर्वमङ्गलसम्पन्ने रेवती सुसूये सुतं श्रुत्वा पुत्रस्य जननं स्नात्वा राजा मुदान्वितः सुवर्णम्भसा चक्रे जातकर्माधिकाः प्रियाः यथाविधि च दानानि दत्त्वा विप्रान्तुसयत् कृतोपनयनं राजा साङ्गान् वेदान् पाठयत् सर्वविद्यानिधिर्जातु धर्मिष्ठ स्त्रवेदाम्बरः धर्मस्य वक्ता कर्ता च रैवतो नाङ्गीयवान् नियुक्तवानथ ब्रह्मा रैवतं मानवे पदे मनवन्तराधिपः श्रीमान् गामससास सधर्मतः इत्थं दिव्याः प्रभावोऽयं संक्षेपेणोपवर्णितः पुराणस्य च माहात्म्यं को वक्तुं विस्तरात् क्षमः श्रोत उवाच कुम्भयोनिस्तो माहात्म्यं विधिं भागवतस्य च श्रुत्वा कुमारं चाभ्यर्च्य स्वाश्रमं पुनराययु
इदं मया भागवतस्य विप्रा महात्म्यमुक्तं भवता समक्ष्यम् शृणोति भक्त्या पठतीह भोगान् भुक्त्वाखिलान् मुक्तिमुपैति चान्ते भुक्त्वाखिलान् मुक्तिमुपैति चान्ते अथ श्री सत्यकामः श्रीस्कन्दपुराणे मानसखण्डे श्रीमद्देवी भागवत महात्म्ये रैवतनामक मनुपुत्रोत्पत्तिवर्णनम् अथ चतुर्थः।